अथैकविंशः सर्गः। ततः सागरवेलायाम् दर्भानास्तीर्य राघवः अञ्जलिम् प्राङ्मुखः कृत्वा प्रतिशिष्ये महोदधेः बाहुम् भुजङ्गभोगाभमुपधायारिसूदनः जातरूपमयैश्चैव भूषणैर्भूषितम् पुरा मणिकाञ्चनकेयूरमुक्ता प्रवरभूषणैः भुजैः परमनारीणामभिमृष्टमनेकधा चन्दनागुरुभिश्चैव पुरस्तादभिसेवितम् बालसूर्यप्रकाशैश्च चन्दनैरुपशोभितम् शयने चोत्तमाङ्गेन सीतायाः शोभितम् पुरा तक्षकस्येव सम्भोगम् गङ्गाजलनिषेवितम् संयुगे युगसङ्काशम् शत्रूणाम् शोकवर्धनम् सुहृदाम् नन्दनम् दीर्घम् सागरान्तव्यपाश्रयम् अस्य ताज पुनः सव्यम् ज्याघातविहतत्वचम् दक्षिणो दक्षिणम् बाहुम् महापरिघसन्निभम् गोसहस्रप्रदातारम् ह्युपधाय भुजम् महत् अद्य मे तरणम् वाथ मरणम् सागरस्य वा इति रामो धृतिम् कृत्वा महाबाहुर्महोदधिम् अधिशिष्ये च विधिवत् प्रयतो नियतो मुनिः तस्य रामस्य सुप्तस्य कुशास्तीर्णे महीतले नियमादप्रमत्तस्य निशास्तिस्रोऽभिजग्मतुः सत्रिरात्रोषितस्तत्र न यज्ञो धर्मवत्सलः उपासत तदा रामः सागरम् सरिताम् पतिम् न च दर्शयते रूपम् मन्दो रामस्य सागरः प्रयतेनापि रामेण यथार्हमभिपूजितः समुद्रस्य ततः क्रुद्धो रामो रक्तान्तलोचनः समीपस्थमुवाचेदम् लक्ष्मणम् शुभलक्षणम् अवलेपः समुद्रस्य न दर्शयति यः स्वयम् प्रशमश्च क्षमा चैव आर्जवम् प्रियवादिता असामर्थ्यफला ह्येते निर्गुणेषु सताम् गुणाः आत्मप्रशंसिनम् दुष्टम् धृष्टम् विपरिधावकम् सर्वत्रोत्सृष्टदण्डम् च लोकः सत्कुरुते नरम् न साम्ना शक्यते कीर्तिर्न साम्ना शक्यते यशः प्राप्तुम् लक्ष्मणलोकेऽस्मिन् जयो वारणमूर्धनि अद्य मद्बाणनिर्भग्नैर्मकरैर्मकरालयम् निरुद्धतोऽयम् सौमित्रे प्लवद्भिः पश्य सर्वतः भोगिनाम् पश्य भोगानि मया भिन्नानि लक्ष्मण महाभोगानि मत्स्यानाम् करिणाम् च करानिह सशङ्खशुक्तिकाजालम् समीनमकरम् तथा अद्य युद्धेन महता समुद्रम् परिशोषये क्षमया हि समायुक्तम् मामयम् मकरालयः असमर्थम् विजानाति धिक्षमामीदृशे जने न दर्शयति साम्ना मे सागरो रूपमात्मनः चापमानय सौमित्रे शरांश्चाशीविशोपमान् समुद्रम् शोषयिष्यामि पद्भ्याम् यान्तुप्लवङ्गमाः अद्याक्षोभ्यमपि क्रुद्धः क्षोभयिष्यामि सागरम् वेलासुकृतमर्यादम् सहस्रोर्मिसमाकुलम् निर्मर्यादम् करिष्यामि सायकैर्वरुणालयम् महार्णवम् क्षोभयिष्ये महादानवसङ्कुलम् एवमुक्त्वा धनुष्पाणिः क्रोधविस्फारिते क्षणः बभूव रामो दुर्धर्षो युगान्ताग्निरिवज्ज्वलन् सम्पीड्य च धनुर्घोरम् कम्पयित्वा शरैर्जगत् मुमोच विशिखानुग्रान् वज्रानिव शतक्रतुः ते ज्वलन्तो महावेगास्तेजसा सायकोत्तमाः प्रविशन्ति समुद्रस्य जलम् वित्रस्तपन्नगम् तोयवेगः समुद्रस्य समीनमकरो महान् स बभूव महाघोरः समारुतरवस्तथा महोर्मिमालाविततः शङ्खशुक्तिसमावृतः सधूमः परिवृत्तोर्मिः सहसासीन्महोदधिः व्यथिताः पन्नगाश्चासन् दीप्ताः स्यादीप्तलोचनाः दानवाश्च महावीर्याः पातालतलवासिनः ऊर्मयः सिन्धुराजस्य सनक्रमकरास्तथा विन्ध्यमन्दरसङ्काशाः समुत्पेतुः सहस्रशः आघूर्णिततरङ्गौघः सम्भ्रान्तोरगराक्षसः
उद्वर्तितमहाग्राहः सघोषो वरुणालयः ततस्तुतम् राघवमुग्रवेगम् प्रकर्षमाणम् धनुरप्रमेयम् सौमित्रिरुत्पत्य विनिश्वसन्तम् मामेति चोक्त्वा धनुरारलम्बे एतद्विनापि ह्युदधेस्तवाद्य सम्पत्स्यते वीरतमस्य कार्यम् भवद्विधाः क्रोधवशम् न यान्ति दीर्घम् भवान् पश्यतु साधुवृत्तम् अन्तर्हितैश्चापि तथान्तरिक्षे ब्रह्मर्षिभिश्चैव सुरर्षिभिश्च शब्दः कृतः कष्टमिति ब्रुवद्भिर्मामेति चोक्त्वा महता स्वरेण इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे एकविंशः सर्गः।